Хари Кришна, а кто это под тремя точечками скрывается? Признавайтесь. Марианна. Я никак не могу сделать. У меня то три точечки, то Инна, то одна фотография, то вторая. Я с телефона не могу исправить. С компьютера я вижу, но я не дома. И не, я даже не вижу, как у меня отображается сейчас. Вы три точечки. Я каждый раз не вижу, что там написано. Ничего не поделать. Должны подсоединиться, да? Можно на участника тыкнуть на участники, и там будет список, и в том списке можно из себя увидеть и удивиться, какой я. И, кстати, там же, если на себя нажать, получается переименовать. А насчет будет, не будет, я не знаю. Махараджу писать, не писать. Будет, да? Ладно, буду здесь. Давайте сейчас я все-таки Гурудеву напишу. Ждать, не ждать. У нас парикрама сегодня была. Я 13 часов дома не была. Вот только вернулась недавно. Но Гурудев, конечно, ему попроще, потому что он там в промежутках отдыхал у себя. А это что слово значит? Обходили святые места. Ездили на Говардхан. Обходили Говардхан, потом ездили там на Чанта-Саровар. О, Гурудев пришел. Да. Хари Кришна. Хари Кришна. Будет, да, Гуру Махарадж? А, сейчас звоню. Смотри, Викрому позвоню пока. Не подходит. О, намаскара. Да, алло. Да, алло. Алло, намаскара. Баварда Дипика. Агатава. Савагатам. Сарвамагатам. Агатам. Сейчас, да, придет. Ага, Тривикрам тоже сейчас подключится, запустит демонстрацию. Хари Кришна. Так, сейчас я тут опять немножко забыл. Сейчас я открою. Ачарья есть или нету? Сейчас присоединится, мы только что говорили с ним. А, хорошо, отлично. Что-то я опять вылетел из головы совсем.
Седьмая. Седьмая. Какой там 14-й был? Гуру Махарадж, завтра только одну лекцию вы будете читать или еще ходить где-то по Варшаве? А, нет, я завтра приеду уже часам к 12, когда парикрама пройдет, и мы сядем, почитаем, расскажем что-то. Скорее всего, в Учагауне мы сейчас планируем это в Учагауне. Спасибо. А послезавтра Говардхан с нами. А послезавтра Теркадамба, Паван Саровар и Вриндакунда. Ага. Послезавтра я буду на парикраме. Начиная с Теркадамба. ओके ओम शुक्लांबरधरं विष्णुं जस्वर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वे विघ्नोपशान्तये गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म गुरवे सर्वलोकानां भेजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः विनायकं गुरुं भानुं ब्रह्म विष्णुमहेश्वरः अभिजायुद्यत्तं भोजतो यस्तुरेरपि सर्वविघ्नचिदेस्मि गणाधिपते नमः ओं कृष्णं कमलपत्राक्षं पुण्यस्थलकीर्तनं वासुदेवं जगद्गुरुं नारायणं हरिं ओं जन्माद्यस्यतः वयाति तरतश्चर्थेश्च भीग्यस्वरत्तेनि ब्राह्महृदायादि कवये मुह्यन्ति यं सूरयः तेजोवरिमृदं यथा विनिमय यत्र त्रिसार्गं रिषधं नस्विना सदा निरस्तकुखहं
कुहकं सत्यं परं धीमहि यं प्रव्रजन्त मनुपेतमपेत कृत्यं द्वैपायन विरहकात जुहाव पुत्रेति तन्मयतयोतरवो विनेदुस तं सर्वभूत हृदयं मुनिमानतोऽस्मि ॐ सहना ओतु सहना भुनक्तु वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः शौनक उवाच सवे निवृत्ति निरस्त सर्वोपेक्षको मुनि कस्य वा बृहति मे ताम आत्मधामस्मत समाप्त न प्रारंभ सवे निवृत्ति निरस्त निरतः निवृत्ति निरतः आत्मा राष्ट्रपुत उवाच आत्मा रामाश्च मुनियो निर्ग्रंथा पुत्रक्रमे पूर्वं कहेतुकीं भक्तिं इत्थं भूतगणो हरि जय समाप्तं जातम् आत्मा रामः त्रयोदश करेक्ट यदा मुदे कौरव सुंजयानां वीरेश्वतो वीरगतिं गतेषु पुरकोदरा विद्धगदा विमर्श भग्नोरुदंडे धृतराष्ट्रपुत्रे भागवत चल रहा है भाई यदा मुदे कौरव सुंजयानां वीरेश्वतो वीरगतिं गतेषु यदा महाभारत युद्धे कौरव सुंजयानां कौरव सैन्यानां वीरगतेषु वीरगतिं प्राप्तवन्तेषु पुरकोदराविद्ध गदाभिमर्ष भग्नोरुदण्डः पुरकोदरेण भीमेन दुर्योधनस्य ऊरुभङ्गः कृतवान् धृतराष्ट्रपुत्रे भर्तृप्रियं द्रौणरिति स्वपश्यन् कृष्णासुतानां स्वपतां शिवांसि उपाहारद्विप्रियमेव तस्य जुगुप्सितं कर्म विगर्हयन्ति भर्तृप्रियं द्रौणरिति स्वपश्यन् भर्तृप्रियकरणाय द्रौणी द्रोणस्य द्रोणस्य पुत्रः द्रौणी अश्वत्थामः कृष्णासुतानां स्वपतां शिरांसि स्वपतां कृष्णसुतानां शयनं कृतवन्तः द्रौपदी पुत्राः उपपाण्डवाः पाण्डुपुत्राः सर्वेषामपि सः शिरांसि क्षयितवान् अश्वत्थामः स्वपतां निद्रां गतवताम् उपहारद्विप प्रियमेव तस्य जुगुप्सितं कर्म विगर्हयन्ति तचोपारात् विप्रियमेव उपाहरत् विप्रियमेव तद्विस्तं कर्म विगर्हयन्ति द्रोणाचार्य पुत्रस्य शिरसि मणि अस्ति तस्य ग्रहणं कृतं उत जुगुप्सितं कर्म तेन कृतं बालकानां स्वपतां शिरच्छेदनं कृतवान् अस्ति अश्वत्थाम अतः जुगुप्सितं निन्दितं कर्म अतः तस्य उपहारत् मणिं गृहीतवान् विप्रियमेव माता शिशूनां निधनं सुतानां निशम्य घोरं परिदप्यमाना उपपाण्डवानां माता द्रौपदी शिशूनां निधनं सुतानां निशम्य श्रुत्वा घोरं परिदप्यमाना तदा रुदत् बाष्पकलाकुलाक्षी तं सान्त्वयन्नाह किरीटमाली तां द्रौपदीं शान्तिं करोदार्थं किरीटमाली उक्तवान्
किमुक्तवान् तदा सुशस्ते प्रसृजामि भद्रे यद् ब्रह्म बन्धोऽसिद आदतायिनः गांडीव मुक्तैर्विशिखैरुपाहरे वाक्रम्य यत्स्नास्ति सिद्धदग्धपुत्रा तदा शुचास्ते प्रमृजामि भद्रे अहमपि शिरं मुण्डनं करिष्यामि ब्रह्मबन्धो शिरः आततायिनः स ब्रह्मबन्धु अस्ति शत्रु अस्ति स आततायिनः विना विचारं शिरच्छेदनं कर्तुं शक्यते आततायि अस्ति अतः गांडीव मुक्तैर्विशिखैरुपाहरे गांडीवस्य शिखद्वारा तस्य शिरसि आसीत् तत् आक्रम्यत् स्नास्यसि दग्धपुत्र मणिगृहान्तरं भवती स्नानं कर्तुं शक्नोसि पुत्राणां दहनं कृत्वा पितिं प्रियां पलुग विचित्र जल्पैः सान्त्वयित्वा अच्युतमित्रसूदः प्रियां पलुग विचित्र जल्पैः पलुग अर्जुनस्य वल्ग विचित्र जल्पैः सा सान्त्वयित्वा तां सान्त्वनं कृत्वा अच्युतमित्रसूदः अन्वाद्रहंसत उग्रधन्वा कपिध्वजो गुरुपुत्रं रथेन कथं गुरुत्वा गुरुपुत्रस्य पृष्ठभागे गतवान् उग्रधन्वा भयंकरं गांडीवं गृहीत्वा कपिध्वजः अर्जुनः गुरुपुत्रं रथेन पराद्रवत् प्राण परिस्पृद्याम् यावदमुं रुद्र भयाद् यथार्कः तेषां गमनं कथमस्ति चेत् पराद्रवत् प्राणपरीप्सृत्या उर्व्यां प्राणरक्षणार्थं पृथिव्याम् इतस्ततः ध्रवणं करोति यावदमुं रुद्र भयाद् यथार्कः अर्कः सूर्यः रुद्रशिवभयात् धावनं कृतवान् तद्वत् गाण्डीवस्य भयात् अश्वत्थामा भावनं करोति यदा शरणमात्मानमैक्षतस्य रान्तवाजिनम् अस्रं ब्रह्मशिरोमेने आत्मत्राणं कुजात्मजः धावनं कृत्वा कृत्वा श्रान्तो जातः शीघ्रगमनं कर्तुं न शक्नोति बाजिगमनं शरणागत ऐक्षता दृष्टवा तदा अस्त्रं ब्रह्मशिरोमेने आत्मत्राणं द्विजात्मजः आत्मत्राणं आत्मरक्षणार्थं ब्रह्मशिरः ब्राह्मणः अग्रजन्म अतोपसृत्य सलिलं सन्दधे तत्र समाहितः अजानन्नुपसंहारं प्राणकोट्स उपस्थिते अथोपसृत्य समीपं गत्वा श्रान्तो जाता तत् जलं दत्तं तस्य समाहितः उपसंहारं प्राणकोट्स उपस्थिते तत्र परीक्षितः जन्म निरूपयिष्यन् आदौ तावत् गर्भस्थ एव अश्वत्थाम्नो ब्रह्म इति वक्तुं कथां प्रस्तौति परीक्षितः कथं जन्म जातं तस्य चरित्रं किम् अस्ति इति पृष्टवान् आसीत् तत् परीक्षित महाराज्ञः कथाश्रवणात् पूर्वं गर्भस्थ एव अश्वत्थामः ब्रह्मास्त्रम् उक्तवान् तत् कथामत्र वर्णयति यदा इत्यभि अभिस्त्रिभिः इत्यादिभिः स्त्रीभिः श्लोकैः
यदा द्रोणी अश्वत्थामा द्रोणी शब्द से अर्थ अश्वत्थामा द्रोणस्य पुत्रः द्रोणी अश्वत्थामा कृष्णासुतानां द्रौपदी पुत्राणां द्रौपद्या नाम कृष्णा अस्ति अतः कृष्णासुतानां अर्थात् द्रौपदीनां यदा तन्माता अरुदत् पुत्रशोकं दर्शितवती तदा तां च सांत्वयन् क्रीटमाली अर्जुनः आहा क्रीटमाली क्रीटी इति प्रसिद्धः नाम्ना अर्जुनस्यापि तां द्रौपदीं सांत्वयन् आहा तृतीयेन अन्वयः तृतीयविभक्त्या तस्य अन्वय कर्तव्यः इति वदति किमिति बालस्य शिरांसि आनीतवानि तपेक्षयामः तस्य शिरांसि बाला केशाहम् आनीतम् मृधे युद्धे यद्यपि पाण्डवापि कौरवा एव युद्धसमये कः श्रेष्ठः कः धर्मात्मा कः अधर्मात्मा इति वक्तुं न शक्यते तस्मिन् समये पांडवा अपि कौरवा एव तेपि कर्णस्य निःशस्त्रम् आसीत् कर्णः तत्र मरणं कृतं ते बहु जाताः द्रोणाचार्यः शस्त्रहीनः ध्यानमग्नः दृष्टद्युम्नः शिरच्छेदं कृतवान् तदपि अन्यायमेव तस्मिन् समये न कर्तव्यं भीष्मः निःशस्त्रो जातः शिखण्डीं दृष्ट्वा तदा अर्जुनः पुनः बाणान् वितरितवान् यथा अधर्मा एव सर्वेपि युद्धनीतिविरुद्धास्सन्ति एते सर्वे अतः उच्यते यथा कौरवाः युद्धनीतिविरुद्धाः कौरव सदृशा एव तथापि कुञ्जे वंशराजः वंशजः दृष्टद्युम्नः किमत्र सृञ्जय किमत्र सृञ्जय वंश सृञ्जय मि धनञ्जय श्री लक्ष्मी धनं अस्तु अग्रे कुत्र अस्ति आमाम् अत्र अग्रे चलामि कुत्र गता किञ्चित् अग्रे पृष्ठे गच्छतु अत्र पाण्डवानां किञ्चित् अग्रे आगच्छतु पृष्ठभागे तृतीय आनीतवान् इत्यादि मुदे युद्धे कौरवाय तथापि किमस्ति सेनापतिरिति सृञ्जयाणां इत्युक्तं सेना आसीत् तर्हि वीरगतिं प्राप्तवन्तः दृष्टद्युम्नः कः अस्ति सेनापतिरस्ति कस्य पाण्डवानां सृञ्जयानाम् इति पाण्डवानाम् इत्यर्थः वीरगतिं सुरगतिम् अथ अनन्तरं गदायाः अभिमर्षेण अभिघातेन भग्नः ऊरुदण्डौ यस्य दुर्योधनस्य ऊरुदण्डौ भग्नौ तथा भूते धृतराष्ट्रपुत्रे
भर्तुरिति भर्तुः दुर्योधनस्य कौरवानां भर्तुः राजा स्मा इति वितर्के कोऽपि न श्रुतवान् तस्मिन् समये किं जातमिति अतः स्मा इति शब्दस्य वितर्के इत्युक्तं संदेहास्पदम् इति एवं प्रियं स्यादिति प्रियत्वे हेतुः वाक्यांतरम् द्रौपदी संतुष्टा भवेत् इति पुनः वदति विप्रियत्वे हेतु जुगुप्सितम् अत्यंत जुगुप्सित विशिष्टम् इति अश्वत्थामेन कृतं कर्म और जुगुप्सितम् निंदनीयमस्ति मित्रंगतानां बालकानां मरणं धारणं कृतवान् मरणं दत्तं घोरं दुस्सहं यथा भवति तथा बाष्पस्य कलाभिः बिंदुभिः आकुले माता द्रौपदी दुस्सहम् अस्ति दुःखं दुस्सहं दुःखेन सोढुं शक्यते इति दुस्सहं दुःखेन सोढुं शक्यते तदा बाष्पस्य कलाभिः बिंदुभिः आकुलः यस्याः नेत्राः नेत्रे बाष्पेण जलबिंदुवेन आकुलः व्याप्तः किरीटस्य एकत्वेपि तदग्राणां बाहुल्यात् किरीटमाली तम् किरीटी इति केवलम् अर्जुनस्य नाम अस्ति स एक एव अस्ति तथापि तदग्राणां ज्येष्ठानामपि बाहुल्यात् किरीटमाली तदेति शुचः शोकाश्रूणि विसृजामि परिमार्जयामि यत् यदा ब्रह्म बंधो ब्राह्मण अधमस्यासि ब्रह्म बंधु शब्दस्य ब्राह्मण अधमः इत्यर्थः यदा ब्राह्मण प्रिय इत्युक्ते मूर्खः इत्यर्थः संस्कृतभाषायाम् अयं ब्राह्मण प्रियः अर्थात् मूर्खः इत्यर्थः तद्वत् ब्रह्म बंधु ब्राह्मणाधमः अश्वत्थामः अग्रिदः गरदश्चैव शस्त्रपाणिर्धनापः क्षेत्रदारहरश्चैव षडेत्याताय षड्रूपाः सन्ति आत्तायिनः अग्निदः अग्नि ददाति यथा लाक्षागृहे अग्निं दत्तवन्तः गरदश्चैव भीमं कृत्पति विषं दत्तवन्तः गरद इति विषः शस्त्रपाणिर्धनापः शस्त्रपाणिः अस्त्रधारिणः धनापः धनहरणं करोति अन्यस्य धनं क्षेत्रदाराहरश्च अन्यस्य क्षेत्रस्य अपहरणं करोति अन्यस्य पत्नीम् अपहरणं कर्तुम् इच्छति यदा उक्त दुर्योधन द्रौपदीम् आहूतवान् एवमेव षडेते हादतायिनः हादतायी शस्त्रपाणिः तेन च पुत्रहन्तृर्लक्ष्यते पुत्रहन्तुः कः अस्ति अश्वत्थाम सोपि आदतायी अस्ति गाण्डीवात् धनुषः मुक्तैः विशिखैः गाण्डीवात् त्यक्ताः शराः अतः शिर आक्रम्य आसं विधाय दग्धपुत्राः स्थास्यसि भवान् दग्धपुत्रैव तिष्ठति स्थास्यसीति पाठान्तरं स्थास्यति इति स्थास्यति इत्यपि पाठान्तरम् अस्ति इति वदति वल्गवः रम्याः विचित्राः जल्पाः भाषणानि तैः सह अर्जुनः वल्गभाषणं सान्त्वनकरणाय द्रौपदी सान्त्वनकरणाय भिन्नभिन्न वल्गभाषणानि कृतानि अर्जुनेन सः अर्जुनः
सदर्शितः बद्धकवचः उग्रं धनुं चापं यस्य कपिः हनुमान् ध्वजे यस्य सः कपिध्वजः यस्य अर्जुनस्य तथोपतिष्ठति कपिः गुरोः पुत्रः अन्वधावतु गुरुपुत्रम् अश्वत्थापम् अन्वधावतु पृष्ठतः धावनं कृतवान् अनु पश्चात् अश्वत्थामः अग्रे गच्छति पृष्ठतः अर्जुनः गच्छति आपतन्तम् आधावन्तं सह द्रौणी आपतन्तं स धावनं करोति रथं विना मार्गे मध्ये मध्ये पतनमपि भविष्यति तस्य कुमारः बालघाती कुमारान् हन्तीति कुमारः कुमारान् बालकान् हन्तीति कुमारः घ्नन्तीति बालघाती उद्विग्नमनाः कम्पितहृदयः अश्वत्थामः भयेन धावनं करोति प्राणपरीप्सुः प्राणसंरक्षणार्थं प्राणां लब्धुमिच्छुः न तु कीर्तिम् अधुना कीर्ति तु गत अश्वत्थामस्य पराक्रमस्य कीर्ति समाप्त शैतानां बालानां हरणं कृतवान् स अतः कीर्ति नास्ति अपकीर्तिरेव अस्ति किन्तु प्राणान् रक्षयितुम् इच्छा अधुना यावद् गमं यावद् धतुं शक्यं तावत् यावद् वेगेन गन्तुम् इच्छति द्रुतं यावद् गन्तुं शक्यते तावत् गमनं गतम् पृथिव्यां पराद्रवत् पलायितः पृथिव्याम् इतस्ततः पलायितः भूत्वा सुतं युद्ध यद्मुद्य सन् रुद्रस्य भयाद् यथा पलायते स्म रुद्रस्य ईश्वरस्य भयात् सर्वेपि पलायिताः सन्ति भयास्तपति सूर्यः भयादिन्द्रश्च कठोपनिषद्मध्ये अस्ति न वा तस्य भयात् यथा सूर्यः पलायनं कृतवान् तद्वत् अर्क इति पाठे वामनपुराणकथा सूचितः विद्युन्माली नाम कश्चित् राक्षसो अभूत् महेश्वरः इति वामनपुराणे अस्ति अत्र अर्क तस्मै रुद्रेण सौवर्णं विमानं दत्तं स्वर्णविमानं दत्तम् अथवा असौ अर्कः अर्कस्य विमानादित्या रात्रिं विलोपितवान् तस्य सौवर्णिविमानं दत्तवान् सुवर्णस्य प्रकाशेन रात्रिर्समाप्ता जाता सूर्यः प्रकाश्य दिनं दिनं तिष्ठ तद्वत् स्वर्णविमानप्रकाशेन अन्धकारः समाप्तो जातः अतः तद्वत् रात्रिं विलोपितवान् रात्रि समाप्ता ततो अर्केन नृतेभिः द्रावयित्वा तद्विमानं पायितं सूर्यः क्रुद्धो जातः रात्रि समाप्ता केवलं दिनमेव अस्ति सूर्यः किरणैः स्वर्णविमानं द्रवीभूतं कृतवान् स्वर्णविमानः द्रवीभूतं गतम् अधोगतं पतनं जातं पुनः रात्रि यथावत् द्रष्टुं शक्यते सर्वैः तच्छ्रुत्वा अर्कद्रवितवत् उक्तं पराद्रवत् व्यादर्कपरा ततो रुद्रस्य क्रूरदृष्ट्या दन्दह्यमानः पतन् वाराणस्याम्बयुतो लोलार्कनाम्ना भुविः प्रसिद्धः काश्यामस्ति अद्र तत्रापि कुण्ड अस्ति सूर्यकुण्ड इति लोलार्कनाम्ना प्रसिद्धः काश्यां तत्र
तत्र आगत्य पतितं तद् विमानं स्वर्णविमानम् अर्कैव यदा अशरणं रक्षरहितं रक्षकरहितं अश्वत्थामस्य रक्षः कोऽपि नास्ति पलायनमेव रक्षकमस्ति न तस्यापि कुण्ठितत्वा कियद्दूरं पलायनं कर्तुं शक्नोति सः सोपि कुण्ठितः श्रान्तः अग्रे अग्रे अपसरयतु वाजनो यस्य तं वाजनो शीघ्रगामी तस्य शीघ्रता समाप्तं कुण्ठितं जातं तो ब्रह्मशिरोऽस्त्रं ब्रह्माश्रम द्विजात्मा इति अदीर्घ दर्शितम् आह ब्रह्माश्रं पुनः किमपि तत्र नास्ति तस्य हस्ते उपसंहारं कर्तुं न शक्नोति अतः तद्गतं गतं ब्रह्माश्रम् अश्वत्थामस्य हस्तात् निर्गतं जातम् अतः तस्य पार्श्वे ब्रह्माश्रमेव नास्ति ब्रह्मास्त्रं समाहितः कृतध्यानः उपसंहारम् अजानतोपि सन्धाने हेतु उपसंहारं कर्तुं न शक्नोति अश्वत्थामः न जानाति तथापि तत् त्यक्तवान् परीक्षितमरणार्थं प्राणकुट्सु इति अग्रे एकविंशति श्लोक यदा स्वयं न जानाति ब्रह्मास्त्र उपसंहारः किमर्थं दत्तवान् तथा प्रादृष्टुतं तेजः प्रचण्डं सर्वतो दिशं प्राणापदम् अभिप्रेक्ष्यं विष्णुं जिष्टुर्वाचः किञ्चित् अधो एकपादमुपरि अस्ति तथा प्रादृष्टुतं तेजः प्रचण्डं सर्वतो दिशं प्राणापदम् अभिप्रेक्ष्यं प्रणापदम् अभिप्रेक्ष्यं विष्णुं जिष्णुरिवाच जिष्णुः उवाच किं वाच अर्जुनः कृष्णकृष्ण महाभाग भक्तानाम् अभयङ्कर त्वमेको दह्यमानानां वर्गोऽसि संस्तुतेः हे कृष्ण ब्रह्माश्रम आगच्छति पश्यतु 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 महाभाग भक्तानाम अभयंकर भक्तानाम अनुग्रहकार भवान अस्ति त्वमेको दशमानानाम अपवर्गो संस्कृते दशमानानाम संसारे निमज्जनानाम भवानेव अपवर्ग मोक्षदायकः अतः अधुना सर्वं ब्रह्मांडं ब्रह्मास्त्रेण जलति किं कर्तव्यं रक्षां करोति इति कृष्णं प्रति जिष्णुं प्रति याचनं करोति विष्णुं प्रति भगवान् कृष्णं अग्रे त्वमाद्य पुरुषः साक्षात् प्रकृते परः मायां विदस्य विचित्य चिच्छक्त्या कैवल्ये आत्मनि त्वमाद्य त्वमेव आदिपुरुषः अस्ति साक्षात् ईश्वरः अस्ति प्रकृते परः बुद्धेरात्मा आत्मान् महापरः मायां उदस्य चिच्छक्त्या कैवल्यत्म मायामपि भवान् युदस्य निरस्य स्वकीय चिच्छक्त्या कैवल्यस्थितौ सर्वदा तिष्ठति आत्मनिष्ठोऽसि भवान् स एवं जीवलोकस्य मायामोहितचेतसः विधिस्य स्वेन वीर्येण श्रेयो धर्मी लक्षणं धर्मादि लक्षणं स एवं जीवलोकस्य माया मोहितचेतसः
जीवलोकस्य माया मोहेन चित्तम अपहृतवान अस्ति विदस्य स्वेन वीर्येण श्रेय स्वपराक्रमेण स्वज्ञानेन भवान श्रेय विधास्यसि धर्मादिलक्षणं सर्वं भवानेव कर्तुं शक्नोति तथायं चावतारास्ते बहवो भुवो भारजहीर्षय स्वानां चारण्यभावानां अनुध्यानाय च असकृत् वारं वारं भवान् अयञ्च अवतारः ते अयं कृष्णावतारः भूभारं जिहीर्षय निराकरणाय भूभारस्य निराकरणाय भवान् अत्र आगतवान् अस्ति अतः स्वानां च अनन्यभावानाम् अनुध्यानाय च स्वानाम स्वकीय स्वकीय जनाः सन्ति अरण्यभावेन चिन्तकाः सन्ति अतः भवान् असकृत् वारं वारम् अवतारं करोत्येव अग्रे किञ्चित् अग्रे किमिदं स्वीकृते स्वीकृतो वेति देवदेव न वेद्यमं सर्वतो मुखमायाति तेज परमदारुणं किमिदं स्वीकृतो वा इति किमस्तिदं संदेहो जातः किमस्ति इति हे देवदेव न वेद्यहं न वेद्म्यहं अहं न वेद्मि अहं न जानामि सर्वतो मुखमायाति सर्वत्र व्याप्तमस्ति इतस्ततः तेज परम दारुणमस्त भयंकर तेज आगच्छति श्री भगवान वाच वेथेदम द्रोणपुत्रस्य वाममस्त्रं प्रदर्शितं नैवासौ वेद संहारः प्राणबाधा उपस्थिते हे अर्जुन इदं व्यथा इदं जानासि भवान् भवान् जानाति वा द्रोणपुत्रस्य ब्रह्मास्त्रमस्तिदम् एम ब्रह्म अश्वत्थामा नैवासव्येद संहार उपसंहार कर्तुम न जानात प्राणबाध उपस्थिते सति प्राणापहरण समय आगता तथापि त ब्रह्मास्त्र उपसंहार कर्तुम ज्ञानम तस्य नास्ति न ह्यस्य अन्यतमं किञ्चित् अस्त्रं प्रत्यवकर्षणम् ह्यास्त्र तेज उन्नतम् अस्त्रज्ञो ह्यस्य तेजसा अयस अन्यतमं किञ्चिदस्त्रं ब्रह्मास्त्रात् अधिकं किमपि अस्त्रं नास्ति प्रत्यवकर्षणं तस्य आकर्षणकरणाय सुदर्शनचक्रमपि किमपि न कर्तुं शक्नोति ब्रह्मास्त्रं सुदर्शनेन अपि अहं कर्तुं न शक्नोमि अतः जयह्यस्त्रतेजः उन्नतम् उन्नतम् अस्त्रज्ञो असतेस हे अर्जुन भवान् जानाति असतेस भवानेव जातुं शक्नोति अतः जह्या स्वकीयं ब्रह्मास्त्रं दत्त्वा उपसंहारं करोतु उन्नद्धम अस्त्रज्ञः भवान् अस्त्रज्ञम् अस्त्रं जानाति इति अस्त्रज्ञः स्वकीयतेस तमपि उपसंहारं कर्तुं शक्नोसि इति बोधं कारयति श्रीधरा किं वदतु ततः अस्रा सर्वतोदिशं प्रादुष्कृतं प्रकटीभूतं तेजः तदिपेक्षा अर्जुनः कृष्ण उवाच कृष्णम् उवाच कृष्णं प्रति उक्तवान् प्रस्तुतं विज्ञापयितुं प्रथमं स्तौति कृष्णं प्रति याचनाकरणाय तत्पूर्वं कृष्णं स्तौति स्तुतिं करोति चतुर्भिः श्लोके संस्कृते हेतुः दह्यमानानां तस्याः भवानेव नाशकः अस्ति संसाररोगस्य नाशकः भवानेव अस्ति यथा त्वम् ईश्वरः साक्षात् भवान् कृष्णस्तु भगवान् स्वयम् अस्ति ईश्वरस्तु कुतः यथा प्रकृते प्राप्य प्रकृति अपि किं भवान् तं किमपि न कर्तुं शक्नोति कुतः यथा आद्यः प्रकृतेः
भवानी पूर्व आसी कर्ण तो विकार मायां युदस्य अभिभूय मायामपि तिरस्कारं कृत्वा कैवल्य रूपे आत्मनि एव स्थितः भवान् मायाधारी शरीरं गृहीतवान् तथापि ब्रह्मनिष्ठां न त्यक्तवान् ब्रह्मनिष्ठा सदापि अस्ति अतः उच्यते अहं ब्रह्मचारी इति कृष्णः अखंड ब्रह्मचारी अस्ति अखंड ब्रह्मचारी इत्यस्य को अर्थः तो ब्रह्मचर्यम न जाता हुआ न गतम हुआ ब्रह्मचर्य कृष्णस्य शारीरिक ब्रह्मचर्य में चिंतयामश्चेत् एकैकस्य कृते दश पुत्रा जाता शारीरिक ब्रह्मचर्यम तत्र नास्ति किमस्ति ब्रह्मणि ब्रह्म भावेन सदा चरति इति ब्रह्मचारी ब्रह्म भावेन सदा चरति लोके अतएव स ब्रह्मचारी इत्युच्यते अखंड ब्रह्मचारी अखंडात्मनि परमात्मनि सदा निष्ठा ब्रह्मनिष्ठतया चरति ब्रह्म भावेन तिष्ठति अतः स ब्रह्मचारी इत्युच्यते लोकगत ब्रह्मचर्य आश्रम गृहस्थ आश्रम वानप्रस्थ आश्रम सर्वत्रापि ब्रह्मचर्यम नाम नियम पालन ये नियम सन्ति गृहस्थानां तं पालन करो चेत् स गृहस्थ ब्रह्मचारी वानप्रस्थ नियमं पालयति चेत् वानप्रस्थ ब्रह्मचारी नैष्ठिक ब्रह्मचारी नैष्ठिक नियमान पालयति तो नैष्ठिक ब्रह्मचारी किंतु ब्रह्म भावेन चरति ब्रह्मचारी स ब्रह्मनिष्ठा भवितुम् अर्हति न अन्य स गृहस्थो भवितुम् अर्हति वानप्रस्थो भवितुम् अर्हति अस्तु ब्रह्मज्ञाने पञ्चानां समान स्थितिरस्ति सुखत्यागी कृष्णभोगी सुखत्यागी सुखमहर्षि महात्यागी अस्ति कृष्णः भोगी अस्ति नृपो जनक राघव जनक एवं राघव राजा राजानो वशिष्ठ कर्म कर्ता च मीठा होगा आपका वशिष्ठ कर्म कर्ता च स कर्मकारं पौराहित्यं करोति किंतु पंचेति ज्ञानेन समा पंचेपि समान ब्रह्मज्ञाने ब्रह्मनिष्ठायां सर्वेपि समाना एव भेदो नास्ति कथं समानं ब्रह्मभावेन चरन्ति एते सर्वाणि कार्याणि ब्रह्मभावेनैव साधयन्ति त कृष्णः अच्युत इत्युच्यते ब्रह्मभावात् च्युतिर्तस्य नास्ति कदापि अतः अच्युतः ब्रह्मचर्यं न गतम् इति अच्युत इति नास्ति शारीरिक ब्रह्मचर्य तो गतमस्त कि ब्रह्म भाव कदा न गतवा ब्रह्म स्वरूप अधो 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 भाग न गतवा अतः स ब्रह्मचारी ते पंचे कृष्णभोगी सुखत्यागी नृपो जनक राघव वशिष्ठ कर्म कर्ता च पंचे ते ज्ञान समाह तत्रह अतः मायामपि विसृज्य भवान् कैवल्य तिष्ठति सदा त्रिवर्गदातापि मोक्षदाता भवान् अस्ति त्वमेव इत्याह यस्त्वं मायाभिभूयः सिद्धः स एव च धर्मादिफलम् उपासितास्त्वं विधत्से स्वेदवीर्येण प्रभावे उपासनं कृत्वा पुण्यकर्म धर्मकर्मान् कुर्वन्ति यज्ञयागादि कुर्वन्ति तेषां कृते त्रिवर्गः त्रिवर्गो नाम स्वर्गः सरौ इयं सरौ स्वर्गनाकं त्रिवर्ग इति स्वर्गस्य नाम अस्ति तथा च अनेन अवतारेण तव साधुपक्षपातो लक्षितः अधुना कृष्णः भवान् साधुपक्षपातः सज्जनानां
पक्षपात साधु नाम कहा साधु साधु वेशधारी साधु नास्ति संन्यास वेशधारी साधु नास्ति सदा अनुकूल साधुनाम कृते ना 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 साधनोति परकार्यम श्रेष्ठम कार्यम यः सः साधुः साधनोति परम कार्यम श्रेष्ठम कार्यम पराणाम कार्यम सः साधुः ना ना पक्षपातः इत्युक्ते अनुकूलः ना ना पक्षपात मीन्स एकस्मिन् पक्षे तिष्ठति आमाम् एतदेव अतः भवान् साधुपक्षपातः अतः यः साधु सत्कार्यं करोति साधनोति परकार्यं तेषां पक्षं भवान् गृह्णाति आमाम् असाधुकार्यं यः करोति साधु तस्य पक्षं न करोति भवान् साधुकार्यं यः करोति स एव श्रेष्ठः अस्ति भगवान् प्रति अतः साधुपक्षपातः श्रेष्ठ कर्म करोति तेषां पक्षपात भवान् करोति अर्थात् सज्जनानां पक्षपात अतः उक्तं गीताया यदा यदा धर्मस्य ज्ञानिर्भवेद्भावतः किमस्ति तत्र साधूनां साधूनां रक्षणार्थम् आगतं न वा धर्म संस्थापनापाय संभवामि युगे युगे परित्राणाय साधूनां विनाशाय दुष्कृताम् परित्राणाय साधूनां साधूनां संरक्षणाय सदा अवतारं करोति इति उच्यते अतः साधूनां संन्यासनामिति नास्ति ये सज्जनाः सन्ति सत्कार्यं कुर्वन्ति पराणाम् उपकारं कुर्वन्ति ये सर्वेपि साधवाः सन्ति स गृहस्थो भवतु ब्रह्मचारी भवतु सन्यासी भवतु वा यः कोऽपि भवतु ये साधु सन्यासी भिन्नः साधु भिन्नः भिक्षु भिन्नः किं भूभारवहणं मदिच्छा मात्रेण न भवति तत्र स्वानां ज्ञातीनाम् अनुध्यानाय च तथा अनन्यभावानाम् एकान्तभक्तानां ज्ञातीनां ज्ञाती संबंधी का संबंधी भवितुम् अर्हति अनन्य भक्तः मम संबंधी भवति स मम संबंधी ज्ञातीनां अनुसंधानाय अनुध्यानाय तथा अनन्य भावानां एकांत भक्तानां च संरक्षणाय भवान् अवतारं करोति एवं स्तुत्वा एवं स्तुतिं कृतवान् प्रथमं भगवान कृष्ण एवम अस्ति यतो हि ब्रह्मास्त्र आगच्छति समीपे किं कर्तुं शक्नोति एवं स्तुत्वा प्रस्तुतं ज्ञापयति किमिति किमात्मविदं कुतो वा आयात् किमत्र आगच्छति श्रूयति वितर्के अग्रे किञ्चित् शीघ्रम् इदं द्रोणपुत्रस्य ब्रह्मास्त्रमिं ब्राह्मस्त्रं तेन च प्राणबाधे उपस्थे प्राप्ते प्रदर्शितं केवलं कुशल इत्यर्थः असौ उपसंहारं न वेद प्राणापहरणमपि भवितुम् अर्हति किन्तु उपसंहारं न कृतवान् कर्तुं न शक्नोति एतच्च त्वं तु व्यर्थ भवान् जानाति अर्जुन उपसंहारं कर्तुं भवान् जानाति एव तद् मन्त्रं भवान् जानाति ब्रह्मास्त्रस्य उपसंहरणमन्त्रम् तो प्रत्यवकर्षणम् पुरुषत्वकरम् निवर्तकम् इत्यर्थः प्रत्यपकर्षणम् स्वकीयं प्रति आकर्षणं करोतु उपसंहारं करोतु स्वकीये ब्रह्मास्त्रे तस्यापि स्थानं ददातु भवतां पार्श्वे ब्रह्मास्त्रमस्ति तस्मिन्नेव ब्रह्मास्त्रे अस्यापि उपसंहारं करोतु पुरुषत्वकरं करोतु अतः असतेजः उन्नतम् उत्कण्ठम् विजृम्भितम् इत्यर्थः उत्कण्ठम् आगच्छति विजृम्भितं भवति अधुना ब्रह्मास्त्रे सैव जहि ध्यातया भवतां पार्श्वे ब्रह्मास्त्रमस्ति तस्य ब्रह्मास्त्र अस्मात् अश्वत्थामस्य ब्रह्मास्त्रस्यापि घातनं कर्तुं भवान् शक्नोति
तत्प्रयुक्त चास्त्रृत्य स्वयं उपाय भवान अपि ब्रह्मास्त्र उपशमन करोतु तस्यापि उपशमन करोतु यतः त्वम् अस्त्रज्ञोऽसि सर्वास्त्र प्रयोग कुशलोऽसि सर्वानाम् अस्त्राणां प्रयोग कर्तुं भवान् जानाति अश्वत्थामा सर्वं न जानाति अतः भवान् चिन्ता न करोतु ब्रह्मास्त्रस्य उपसंहरणं करोतु शीघ्रं करोतु समीपे आगच्छति उज्जृंभणं कृत्वा आगच्छति अर्जुनं प्रत्येव अर्जुनः वाञ्छति अर्जुनः वाञ्छति कृष्णः करोति इति कृष्णः चिन्तयति अहं किमर्थं करोमि अर्जुनः वदति कृष्णं प्रति अयं आगच्छति भवान् तस्य उपसंहरं करोतु भवान् भगवान् अस्ति एवमस्ति एवमस्ति स्तुतिं करोति कृष्णः जानाति अर्जुनः मां प्रति वदति भवान् उपसंहरं करोति इति अहं न करोमि भवान् सर्वं जानाति अतः भवान् एव करोतु इति अर्जुनं प्रति कृष्णः उक्तवान् ठीक है अलमित मन्य ओम सहना भवतु सहनो भुनक्तु सवीर्यंकरवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति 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 बैटरी भी समाप्त प्रायमस्ति चार्जर भी समाप्त प्रायमस्ति अधुना हम त्रिशूर मध्ये आपने स्थितोस्मि त्रिशूर मध्ये आगतवान् अत्र मंदिरम आसीत् शिवमंदिरम इत्यादि कृष्णमंदिरम दर्शनार्थम आगतवान् विलंबो जातः अत्रैव सेवन ओ क्लाक जातम इदं मम मित्रस्य वापनम अस्ति अत्र उपविश्य अहं पाठितवान् अद्य कक्षा एवं जातम राजस्थान राजस्थानीया सन्ति एते मम गृहे बालकरूपे तिष्ठन्ति ओके नमस्कारः अद्य नमस्कारः धन्यवादः स्पेसिबा हरे कृष्ण।